ॐ श्री ललिताम्बिकायै नमः। अस्य श्रीललितासहस्रनामस्तोत्रमाला महामन्त्रस्य वशिन्यादिवाग्देवता ऋषयः अनुष्टुप् छन्दः। श्रीललिता परमेश्वरी देवता श्रीमद्वाग्भवकूटेटि बीजं मध्यकूटेटि शक्तिः शक्तिकूटेटि कीलकम् मूलप्रकृतिरिति ध्यानम्। श्रीललिता महात्रिपुरसुन्दरी प्रसाद सिद्धि द्वारा सकल चिंतित फल अवाप्त्यर्थे जपे विनियोगः। ध्यानम् सिन्धूरारुण विग्रहां त्रिनयनां माणिक्यमौळि स्फुरत्तारानायकशेखरां स्मितमुखीम् आपेन वक्षोरुहाम् पाणिभ्याम् अलिपूर्णरत्नचषकं रक्तोत्पलं बिभ्रतीं सौम्यां रत्नघटस्थरक्तचरणां ध्यायेत् पराम् अम्बिकाम्। अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशपुष्पबाणचापाम् अणिमादिभिरावृतां मयूखैः अहम् इत्येव विभावये भवानी। ध्यायेत् पद्मासनस्थां विकसितवदनां पद्मपत्रायताक्षी हेमाभां पीतवस्त्रां करकलितलसत् हेमपद्मां वराङ्गी सर्वालङ्कारयुक्तां सततम् अभयतां भक्तनम्रां भवानी श्रीविद्यां शान्तमूर्तिं सकलसुरनुतां सर्वसम्पत्प्रदात्री सकुङ्कुमविलेपनाम् अलिकचुम्बिकस्तूरिका समन्दहसितेक्षणां सशरचापपासाङ्कुशाम् अशेषजनमोहिनीम् अरुणमाल्यभूषाम्बरां जपाकुसुमभासुरां जपविधौ स्मरेत् अम्बिका। ॐ